पश्यादित्यान् वसून् रुद्रान्। पश्यादित्यान् वसून् रुद्रान्। अश्विनौ मरुतस्तथा। अश्विनौ मरुतस्तथा। बहून्यदृष्टपूर्वाणि। बहून्यदृष्टपूर्वाणि। पश्याश्चर्याणि भारत। पश्याश्चर्याणि भारत। इहैकस्थं जगत्कृत्स्नम्। इहैकस्थं जगत्कृत्स्नम्। पश्याद्य सचराचरम्। पश्याद्य सचराचरम्। मम देहे गुडाकेश। मम देहे गुडाकेश। यच्चान्यद्द्रष्टुमिच्छसि। यच्चान्यद्द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम्। न तु मां शक्यसे द्रष्टुम्। अनेनैव स्वचक्षुषा। अनेनैव स्वचक्षुषा। दिव्यं ददामि ते चक्षुः। दिव्यं ददामि ते चक्षुः। पश्य मे योगमैश्वरम्। पश्य मे योगमैश्वरम्। सञ्जय उवाच। सञ्जय उवाच। एवमुक्त्वा ततो राजन्। एवमुक्त्वा ततो राजन्। महायोगेश्वरो हरिः। महायोगेश्वरो हरिः। दर्शयामास पार्थाय। दर्शयामास पार्थाय। परमं रूपमैश्वरम्। परमं रूपमैश्वरम्। अनेकवक्त्रनयनम्। अनेकवक्त्रनयनम्। अनेकाद्भुतदर्शनम्। अनेकाद्भुतदर्शनम्। अनेकदिव्याभरणम्। अनेकदिव्याभरणम्। दिव्यानेकोद्यतायुधम्। दिव्यानेकोद्यतायुधम्। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा। बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत। इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरम्। मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा। दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच। एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः। दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम्। अनेकाद्भुतदर्शनम्। अनेकदिव्याभरणं। दिव्यानेकोद्यतायुधम्।